श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 32 सर्गः। सहस्रार्जुनेन रावणबन्धनम्। नर्मदापुलिने यत्र राक्षसेन्द्रः सुदारुणः पुष्पोपहारं कुरुते तस्माद्देशाददूरतः। अर्जुनो जयतां श्रेष्ठः माहिष्मत्याः पतिः प्रभुः क्रीडते सह नारीभिः नर्मदातोयमाश्रितः। तासां मध्यगतो राजा रराज च तदार्जुनः करेणूनां सहस्रस्य मध्यस्थ इव कुञ्जरः। जिज्ञासुः स तु बाहूनां सहस्रस्योत्तमं बलं रुरोध नर्मदावेगं बाहुभिर्बहुभिर्वृतः। कार्तवीर्यभुजासक्तं तज्जलं प्राप्य निर्मलं कूलोपहारं कुर्वाणं प्रतिस्रोतः प्रधावति। समीननक्रमकरः स पुष्पकुशसंस्तरः स नर्मदाम्भसो वेगः प्रावृत्कालैवा बभौ। स वेगः कार्तवीर्येण सम्प्रेषित इवाम्भसः पुष्पोपहारं सकलं रावणस्य जहारः। रावणोऽर्धसमाप्तं तम् उत्सृज्य नियमं तदा नर्मदां पश्यते कान्तां प्रतिकूलां यथा प्रियाम्। पश्चिमेन तु तं दृष्ट्वा सागरोद्गारसन्निभं वर्धन्तम् अम्भसो वेगं पूर्वाम् आशां प्रविश्यतु। ततोऽनुभ्रान्तशकुनां स्वभावोपरमे स्थितां निर्विकाराङ्गनाभासाम् अपश्यद्रावणो नदीम्। सव्येतरकराङ्गुल्या सशब्दं च दशाननः वेगप्रभवमन्वेष्टुं सोदिशत्सुकसारणौ। तौ तु रावणसन्दिष्टौ भ्रातरौ शुकसारणौ व्योमान्तर्गतौ वीरौ प्रस्थितौ पश्चिमामुखौ। अर्धयोजनमात्रं तु गत्वा तौ रजनीचरौ पश्येतां पुरुषं तोये क्रीडन्तं सह योषितम्। बृहत्सालप्रतीकाशं तोयव्याकुलमूर्धजं मदरक्तान्तनयनं मदव्याकुलतेजसम्। नदीं बाहुसहस्रेण रुन्धन्तम् अरिमर्दनं गिरिं पादसहस्रेण रुन्धन्तमिव मेदिनीम्। बालानां वरनारीणां सहस्रेण समावृतं समदानां करेणूनां सहस्रेणेव तमद्भुततमं दृष्ट्वा राक्षसौ शुकसारणौ सन्निवृत्ता उपागम्य
रावणं तम् अधोचतुः। बृहत्सालप्रतीकाशः कोऽप्यसौ राक्षसेश्वरः नर्मदां रोधवद्रुद्ध्वा क्रीडापयति योषितः। तेन बाहुसहस्रेण सन्निरुद्धजला नदी सागरोद्गारसङ्काशान् उद्गारान् सृजते मुहुः। इत्येवं भाषमाणौ तौ निशाम्य सुखसारणौ रावणोऽर्जुन इत्युक्त्वा प्रययौ युद्धलालसः। अर्जुनाभिमुखे तस्मिन् रावणे राक्षसाधिपे चण्डः प्रवाति पवनः सनादः सरजास्तदा। सकृदेव कृतो रावः स रक्तप्रेषितो घनैः महोदरमहापार्श्वधूम्राक्षसुकसारणैः। संवृतो राक्षसेन्द्रस्तु तत्रागाद्यत्र चार्जुनः अदीर्घेणैव कालेन स तदा राक्षसो बली। तं नर्मदाह्रदं भीमम् आजगामाञ्जनप्रभः स तत्र स्त्रीपरिवृतं वासिताभिरिव नरेन्द्रं पश्यते राजा राक्षसानां तदार्जुनम्। सरोषाद्रक्तनयनः राक्षसेन्द्रो बलोद्धतः इत्येवम् अर्जुनामात्यान् आह गम्भीरया गिरा। अमात्याः क्षिप्रमाख्यात हैहयस्य नृपस्य वै युद्धार्थी समनुप्राप्तः रावणो नाम राक्षसः। रावणस्य वचः श्रुत्वा मन्त्रिणोऽधार्जुनस्य ते उत्तस्थो सायुधास्त्राश्च रावणं वाक्यमब्रुवन्। युद्धस्य कालो विज्ञेयः साधु भो साधु रावण यः क्लीबं स्त्रीवृतं चैव योद्धुम् उत्सहते नृपम्। स्त्रीसमक्षं कथं यत्तत् योद्धुमुत्सहसेऽर्जुनम् वासितामध्यगं मत्तं शार्दूलैव कुञ्जरम्। क्षमस्वाद्य दशग्रीव चोष्यतां शर्वरी त्वया युद्धे श्रद्धा च यद्यस्ति स्वस्तात समरेऽर्जुनम्। यद्यद्यास्ति मतिर्योद्धुं युद्धतृष्णा समावृता निहत्यास्मांस्ततो युद्धम् अर्जुनेनोपयास्यसि। ततस्ते रावणामात्यैः अमात्याः पार्थिवस्य तु सूदिताश्चापि ते युद्धे भक्षिताश्च बुभुक्षितैः। ततो हलहला शब्दः नर्मदातीराबभौ अर्जुनस्यानुयातॄणां रावणस्य च मन्त्रिणाम्।
इषुभिस्तोमरैः शूलैः त्रिशूलैर्वज्रकर्षणैः स रावणान् अर्दयन्तः समन्तात् समभिद्रुताः हैहयाधिपयोधानां वेग आसीत् सुदारुणः स नक्रमीनमकरसमुद्रस्येव निस्वनः रावणस्य तु ते मात्याः प्रहस्तशुकसारणाः कार्तवीर्यबलं क्रुद्धाः निर्दहन्ति स्म तेजसा अर्जुनाय तु तत्कर्म रावणस्य समन्त्रिणः क्रीडमानाय कथितं पुरुषैर्द्वाररक्षिभिः श्रुत्वा न भेतव्यमिति स्त्रीजनं तं ततोऽर्जुनः उत्ततारजलात् तस्मात् गङ्गातोयादिवाञ्जनः क्रोधदूषितनेत्रस्तु सततोऽर्जुनपावकः प्रज्ज्वालमहाघोरः युगान्त इव पावकः सतोर्नतरमादाय वरहेमाङ्गदो गदाम् अभिदुद्रावरक्षांसि तमांसीव दिवाकरः बाहुविक्षेपकरणां समुद्यम्य महागदां गारुडं वेगमास्थाय चापपातैव सोऽर्जुनः तस्य मार्गं समारुध्य विन्ध्योऽर्कस्येव पर्वतः स्थितो विन्ध्यैवाकम्प्यः प्रहस्तो मुसलायुधः ततोऽस्य मुसलं घोरं लोहबद्धं महोद्धतः प्रहस्तः प्रेषयन् क्रुद्धः ररास च यथाम्बुदः तस्याग्रे मुसलस्याग्निः अशोकापीडसन्निभः प्रहस्तकरमुक्तस्य बभूव प्रदहन्निव अथायान्तं तु मुसलं कार्तवीर्यस्तदार्जुनः निपुणं वञ्चयामास स गदो गदविक्रमः ततस्तम् अभिदुद्राव प्रहस्तं हैहयाधिपः भ्रामयानो गदां गुर्वीं पञ्चबाहुशतोच्छ्रया तथा हतोऽतिवेगेन प्रहस्तो गदया तदा निपपात हतः शैलः वज्रिवज्रहतो यथा प्रहस्तं पतितं दृष्ट्वा मारीचशुकसारणाः समहोदरधूम्राक्षाः ह्यपसृष्टारणाजिरात् अपक्रान्तेष्वमात्येषु प्रहस्ते च निपातिते रावणोऽभ्यद्रवत् तूर्णम् अर्जुनं नृपसत्तमम् सहस्रबाहोस्तद्युद्धं विंशद्बाहोश्च दारुणं नृपराक्षसयोस्तत्र चारब्धं रोमहर्षणम् सागराविव संरब्धौ
चलन्मूलाविवाचलौ तेजोयुक्ताविवादित्यौ प्रदहन्ताविवानलौ बलोद्धतौ यथा नागौ वासितार्थे यथा वृषौ मेघाविव विनर्दन्तौ सिंहाविव बलोत्कटौ रुद्रकालाविव क्रुद्धौ तदा तौ राक्षसार्जुनौ परस्परं गदाभ्यां तौ ताडयामास तुर्भृशम् वज्रप्रहारान् अचला यथा घोरान् विषेहिरे गदाप्रहारांस्तौ तत्र सेहाते नरराक्षसौ यथा शनिरवेभ्यस्तु जायतेऽथ प्रतिश्रुतिः तथा तयोर्गदापोथैः दिशः सर्वाः प्रतिश्रुताः अर्जुनस्य गदा सा तु पात्यमाना हितोरसि काञ्चनाभं नभश्चक्रे विद्युत्सौदामनि यथा तथैव रावणेनापि पात्यमाना मुहुर्मुहुः अर्जुनोरसि निर्भाति गदोल्केव महागिरौ नार्जुनः खेदमायाति न राक्षसगणेश्वरः इदमासीत् तयोर्युद्धं यथा पूर्वं बलीन्द्रयोः शृङ्गैरिव वृषा युध्यन् दन्ताग्रैरिव कुञ्जरौ परस्परं तौ निघ्नन्तौ नरराक्षससत्तमौ ततोऽर्जुनेन क्रुद्धेन सर्वप्राणेन सा गदा स्तनयोरन्तरे मुक्ता रावणस्य महोरसी वरदानकृतत्राणे सा गदा रावणोरसी दुर्बलेव यथा वेगं द्विधा भूत्वा पतत्क्षितौ सत्त्वर्जुनप्रमुक्तेन गदापातेन रावणः अपासर्पद्धनुर्मात्रं निशसाद च निष्टनन् सविह्वलं तदा लक्ष्य दशग्रीवं ततोऽर्जुनः सहसोत्पत्य जग्राह गरुत्मानिव पन्नगम् सतं बाहुसहस्रेण बलाद्गृह्य दशाननं बबन्ध बलवान् राजा बलिं नारायणो यथा बध्यमाने दशग्रीवे सिद्धचारणदेवताः साध्वीतिवादिनः पुष्पैः किरन्त्यर्जुनमूर्धनि व्याघ्रो मृगमिवादाय मृगराडिव दन्तिनं ननादहैहयो राजा हर्षादम्बुदवन्मुहुः प्रहस्तस्तु समाश्वस्तः दृष्ट्वा बद्धं दशाननं सहतैराक्षसैः क्रुद्धः चाभिदुद्रावपार्थिवम् नक्तं चराणां वेगस्तु तेषाम् आपततां बभौ
उद्भूत आतपापाये पयोदानामिवाम्बुधौ मुञ्च मुञ्चेति भाषन्तः तिष्ठ तिष्ठेति चासकृतो मुसलानि सशूलानि सोत्ससज्ज तदार्जुने अप्राप्तान्येव तान्यासु असम्भ्रान्तस्तदार्जुनः आयुधान्यमरारीणां जग्राहारिनिषूदनः ततस्तैरेव रक्षांसि दुर्धरैः प्रवरायुधैः भित्वा विद्रावयामास वायुरम्बुधरानिव राक्षसांस्त्रासयित्वा तु कार्तवीर्योऽर्जुनस्तदा रावणं गृह्य नगरं प्रविवेश सुहृद्वृतः सकीर्यमाणः कुसुमाक्षतोत्करैः द्विजैः सपौरैः पुरुहूतसन्निभः तदार्जुनः सम्प्रविवेशतां पुरीं बलिं निगृह्येव सहस्रलोचनः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 32 सर्गः।